तमसे रुद्राय मा इमा रुद्राय तमसे रुद्राय तमसे तमसे रुद्राय रुद्राय तमसे कपर्दिने कपर्दिने तमसे रुद्राय रुद्राय तमसे कपर्दिने तमसे कपर्दिने कपर्दिने तमसे तमसे कपर्दिने क्षयद्वीराय क्षयद्वीराय कपर्दिने तमसे तमसे कपर्दिने क्षयद्वीराय कपर्दिने क्षयद्वीराय क्षयद्वीराय कपर्दिने कपर्दिने क्षयद्वीराय प्रक्षयद्वीराय कपर्दिने कपर्दिने क्षयद्वीराय क्षयद्वीराय प्रक्षयद्वीराय क्षयद्वीराय प्रभरामहे प्रक्षयद्वीराय क्षयद्वीराय प्रभरामहे क्षयद्वीराय क्षयद्वीराय प्रभरामहे भरामहे प्रभरामहे मतिर्भरामहे प्रभरामहे मतिः भरामहे मतिर्भरामहे भरामहे मतिः मतिः यथा शंसै यथा यथा समसद सच्छं यथा यथा समसद समसद सच्छं समसत् विपदे विपदे सच्छं समसत् विपदे असत् विपदे विपदे सदसत् विपदे चतुष्पदे चतुष्पदे विपदे सदसत् विपदे चतुष्पदे विपदे चतुष्पदे चतुष्पदे विपदे विपदे चतुष्पदे विश्वं विश्वं चतुष्पदे विपदे विपदे चतुष्पदे विश्वं विपद इति द्विपदे चतुष्पदे विश्वं विश्वं चतुष्पदे चतुष्पदे विश्वं पुष्टं पुष्टं विश्वं चतुष्पदे चतुष्पदे विश्वं पुष्टं चतुष्पद इति चतुःपदे विश्वं पुष्टं पुष्टं विश्वं विश्वं पुष्टं ग्रामे ग्रामे पुष्टं विश्वं विश्वं पुष्टं ग्रामे पुष्टं ग्रामे ग्रामे पुष्टं पुष्टं ग्रामे अस्मिन् अस्मिन् ग्रामे पुष्टं पुष्टं ग्रामे अस्मिन् ग्रामे अस्मिन् अस्मिन् ग्रामे ग्रामे अस्मिन् अनातुरम् अनातुरम् अस्मिन् ग्रामे ग्रामे अस्मिन् अनातुरम् अस्मिन् अनातुरम् अनातुरम् अस्मिन् अस्मिन् अनातुरम् अनातुरमित्यनातुरम्